मित्राणि नमस्कारः। सप्तमपाठस्य पञ्चमभागं पठामः। अस्मिन् भागे अपि लङ्लकारस्य क्रियापदानां निर्माणम् अस्माभिः ज्ञातव्यम् अस्ति। इदानीं भवतां कृते चित्राणि दर्शयित्वा एकां कथां वदामि। कथायां रिक्तस्थानानि अपि सन्ति। तानि अहं न पूरयामि, परञ्च क्रियापदस्य निर्माणार्थम् उपसर्गस्य, धातोः च निर्देशं करोमि। भवन्तः चित्राणि दृष्ट्वा उपसर्गं, धातुं च पठित्वा रिक्तस्थानेषु क्रियापदानि पूरयन्तु। प्रथमं चित्रं पश्यन्तु। एतानि वाक्यानि च ध्यानेन शृण्वन्तु। दाक्षिणात्ये जनपदे महिलारोप्यं नाम नगरम् आसीत्। तस्य समीपे एकः महान् वटवृक्षः। महिलारोप्यं नाम नगरम् आसीत्। आसीत् इति लङ्लकारः अस्ति, अर्थात् नगरं भूतकाले आसीत्। यदि नगरं भूतकाले अस्ति तर्हि वटवृक्षः अपि भूतकाले एव भवति खलु? आम्, सत्यम्। अतः रिक्तस्थाने लङ्लकारस्य एव क्रियापदं लेखनीयम्। कोष्टके अस् इति धातुः दत्तः अस्ति। तस्य लङ्लकारे आसीत् इति क्रियापदं भवति। आसीत् इति रूपं प्रथमपुरुषस्य एकवचनं भवति। तर्हि समग्रं वाक्यं किं भवति? आम्, सम्यक्। तस्य समीपे एकः महान् वटवृक्षः आसीत् इति भवति। इदानीं द्वितीयं चित्रम्, अग्रिमाणि च वाक्यानि पश्यन्तु। तत्र चित्रग्रीवनामकः कपोतराजः सकुटुम्बः निवसति स्म। एकदा जालतण्डुलहस्तः एकः व्याधः तत्र जालतण्डुलहस्तः अर्थात् यस्य हस्ते जालः, तण्डुलः च आसीत्। अत्र रिक्तस्थाने आ इति उपसर्गं योजयित्वा गम् धातोः लङ्लकारस्य एकवचनस्य रूपं पूरणीयम् अस्ति। किमर्थम् एकवचनस्य एव रूपं पूरणीयम् अस्ति? आम्, सम्यक्। यतः यः व्याधः तत्र आगतवान् सः एकः एव अस्ति खलु? उत्तमम्। गम् धातोः लङ्लकारे किं रूपं भवेत्? अगच्छत् इति रूपं भवति। ततः पूर्वम् आ इति उपसर्गम् अपि योजयामः। दीर्घसन्धिं कृत्वा आगच्छत् इति लङ्लकारस्य रूपं भवति। एतत् पदं रिक्तस्थाने पूरयामः। अधुना सम्पूर्णं वाक्यं वदन्तु। आम्, समीचीनम्। एकदा जालतण्डुलहस्तः एकः व्याधः तत्र आगच्छत्। अग्रिमं वाक्यम् अस्ति, वृक्षस्य अधः जालं, कोष्टके प्र इति उपसर्गः अस्ति। सारय इति च धातुः अस्ति। सारय इति धातोः लङ्लकारे असारयत् इति रूपं भवति। ततः पूर्वं प्र इति उपसर्गम् अपि योजयामः। दीर्घसन्धिं कुर्मः। प्रासारयत् इति लङ्लकारस्य रूपं भवति। तर्हि समग्रं वाक्यं किं भवेत्? आम्, सम्यक्। वृक्षस्य अधः जालं प्रासारयत् इति भवति। अग्रिमं वाक्यम्, उपरि च तण्डुलान्। अस्माकं सविधे क्षिप् इति धातुः अस्ति। एतस्य धातोः लङ्लकारस्य
प्रथमपुरुषस्य एकवचनस्य रूपं रिक्तस्थाने पूरणीयम् अस्ति। अक्षिपत् इति लङ्लकारस्य क्रियापदं भवति। उपरि च तण्डुलान् अक्षिपत् इति सम्पूर्णं वाक्यं भवति। तदनन्तरं सः व्याधः स्वयमेव समीपे गत्वा निभृतः। निभृतः अर्थात् अतीव विनीतः। कोष्टके स्था धातुः अस्ति। एतस्य धातोः लङ्लकारस्य एकवचनस्य क्रियापदम् अपेक्षितम् अस्ति। अतिष्ठत् इति लङ्लकारस्य क्रियापदं भवति। एतत् पदं रिक्तस्थाने पूरयामः। स्वयमेव समीपे गत्वा निभृतः अतिष्ठत् इति वाक्यं भवति। अग्रिमं वाक्यं पश्यामः। ततः कपोतशावकाः तण्डुलान्। दृश् धातोः लङ्लकारस्य प्रथमपुरुषस्य बहुवचनस्य रूपं रिक्तस्थाने पूरणीयम् अस्ति। किमर्थं बहुवचनस्य एव? यतः कपोतशावकाः अपि बहुवचने एव सन्ति खलु? समीचीनं। तर्हि अपश्यन् इति लङ्लकारस्य क्रियापदं रिक्तस्थाने पूरयामः। ततः कपोतशावकाः तण्डुलान् अपश्यन् इति वाक्यं भवति। अधुना तृतीयं चित्रं पश्यन्तु। तान् भक्षयितुम् उद्युक्ताः जाले एव बद्धाः इति अग्रिमं वाक्यम् अस्ति। अत्र जाताः इत्यस्मिन् अर्थे भूधातोः लङ्लकारस्य प्रथमपुरुषस्य बहुवचनस्य क्रियापदं रिक्तस्थाने पूरणीयम् अस्ति। भूधातोः अभवन् इति लङ्लकारस्य क्रियापदं भवति। अधुना रिक्तस्थाने पूरयित्वा लिखामः। तान् भक्षयितुम् उद्युक्ताः जाले एव बद्धाः अभवन् इति। कपोतराजं स्मरन्ति खलु? आम्, समीचीनं। कपोतराजः चित्रग्रीवः आसीत्। सः चित्रग्रीवः सपरिवारं बद्धं दृष्ट्वा अहो, न भेतव्यम्, यूयं सर्वे मिलित्वा पाशं नीत्वा उत्पतता। रिक्तस्थाने वद् धातोः लङ्लकारस्य क्रियापदं पूरयामः। अवदत् इति लङ्लकारस्य प्रथमपुरुषस्य एकवचनस्य क्रियापदं भवति। रिक्तस्थानं पूरयित्वा वाक्यम् एवं भवति। चित्रग्रीवः सपरिवारं बद्धं दृष्ट्वा अवदत् अहो, न भेतव्यम्, यूयं सर्वे मिलित्वा पाशं नीत्वा उत्पतता। अधुना अग्रिमं चतुर्थं चित्रं पश्यन्तु। तदा सपाशजालाः कपोताः। उत् उपसर्गपूर्वकस्य पत् धातोः लङ्लकारस्य प्रथमपुरुषस्य बहुवचनस्य क्रियापदम् अपेक्षितम् अस्ति। अपतन् इति पत् धातोः लङ्लकारस्य रूपं भवति। इदानीम् उत् इति उपसर्गम् आरम्भे योजयामः। उत् अपतन् इति भवति। उत् इति उपसर्गस्य त-वर्णस्य स्थाने द-वर्णः भवति इति वयं व्यञ्जनसन्धिप्रकरणे पठितवन्तः। उद् अपतन् इति भवति। मेलनेन उदपतन् इति लङ्लकारस्य रूपं भवति। तदा सपाशजालाः कपोताः उदपतन् इति वाक्यं भवति। अग्रिमं वाक्यम् अस्ति। तस्य वनस्य एकस्मिन् भूभागे चित्रग्रीवस्य सुहृतः हिरण्यकः। अत्र वस् इति धातोः लङ्लकारस्य क्रियापदम् अपेक्षितम् अस्ति। अवसत् इति लङ्लकारस्य क्रियापदं रिक्तस्थाने पूरयामः।
तस्य वनस्य एकस्मिन् भूभागे चित्रग्रीवस्य सुहृत् हिरण्यकः अवसत् इति वाक्यं भवति। अग्रिमं वाक्यम् अस्ति चित्रग्रीवः कपोतैः सह तस्य बिलसमीपे। अत्र अव उपसर्गपूर्वकस्य तृ धातोः लङ्लकारस्य क्रियापदम् अपेक्षितम् अस्ति। तृ धातोः लङ्लकारे प्रथमपुरुषे एकवचने किं क्रियापदं भवति? सम्यक् अतरत् इति क्रियापदं भवति। इदानीम् आरम्भे अव इति उपसर्गम् अपि योजयामः। अव अतरत् इति भवति। मेलनेन अवातरत् इति लङ्लकारस्य क्रियापदं भवति। रिक्तस्थाने पूरयित्वा वाक्यं पठामः। चित्रग्रीवः कपोतैः सह तस्य बिलसमीपे अवातरत्। अग्रिमे चित्रे पश्यन्तु हिरण्यकः किं करोति इति। हिरण्यकः तेषां पाशं। हिरण्यकः कपोतानां पाशस्य कर्तनं कृतवान्। कर्तनं कृतवान् अर्थात् कुतर् दिया अथवा काट् दिया। कर्तनस्य अर्थे कृन्त् इति धातुः भवति। कृन्त् धातोः लङ्लकारे प्रथमपुरुषे एकवचने अकृन्तत् इति क्रियापदं भवति। तर्हि सम्पूर्णं वाक्यं भवति हिरण्यकः तेषां पाशम् अकृन्तत्। अन्तिमं चित्रं पश्यन्तु। एवं ते कपोताः पुनः मुक्ताः अर्थात् ते कपोताः स्वतन्त्राः जाताः। एवं प्रकारेण क्रियापदानां निर्माणम् अस्माभिः सामान्यतया ज्ञातम्। अग्रिमे अभ्यासे मिश्रितप्रश्नानाम् उत्तराणि लिखामः। सप्तमपाठस्य पञ्चमः भागः समाप्तः। अग्रिमे भागे पुनः मिलामः। धन्यवादः।